गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम ओम दिस अष्टचत्वारिंशः भाष्यभागः पठ्यते। तत्र कर्म उपासनं यदुक्तं तस्मिन् विषये कश्चन मीमांसकः आक्षिपते। मीमांसकस्य वेदविषये मीमांसकस्य अभिप्रायः गतपाठे विचारितः। अत्र एतस्मादनन्तरमपि आक्षेपः मीमांसकः एव। आदौ कम् आक्षेपं मनसि कृत्वा भाष्यकारः समाधत्ते इति द्रष्टव्यं। क आक्षेपः? स आक्षेपस्य सिद्धान्तः कस्य सिद्धान्तानुसारेण एवम् अभिप्रायः अस्ति। अतएव एवं तेषाम् आक्षेपं विज्ञाय तस्य मीमांसकानां पक्षं मनसि कृत्वा इदं समाधानम्। अतएव मीमांसकाः वेदम् अङ्गीकुर्वन्ति, किन्तु सर्वत्र कर्मैव पश्यन्ति, ज्ञानं वा सन्यासं वा न पश्यन्ति। क्वचिदेव उपासनाम् अङ्गीकुर्वन्ति। तत्रापि प्रधानतया कर्म इति प्रधानम्। अत एव एवं मन्यन्ते। अयम् अभिप्रायः मीमांसकानामेव। उद्गीतकर्म पदार्थकर्तृस्वरूपाश्रयणञ्च कर्म ज्ञानकर्मभ्यां ज्ञानेन च कर्मणा च आश्रयणमित्युक्ते तमाश्रित्य ज्ञानं भवति, कर्म भवति, फलमपि भवति। फलमपि तत् प्राणप्राप्तिरेव। तत् प्राणमाश्रित्य कर्म क्रियते, प्राणमाश्रित्यैव उपासनं भवति। उभयोरपि आश्रयभूतः प्राणः। अतः उच्यते उद्गीतकर्म पदार्थकर्तृ। कर्मपदार्थकर्तृ इत्युक्ते कर्मकर्तृ। उद्गीतकर्मकर्ता ऋग्वेदे यज्ञे उद्गीतकर्म करोति। तस्य स्वरूपं किं? प्राणः। प्राणेनैव स जीवति। प्राण इत्युक्ते हिरण्यगर्भः। मृत्युः इति अशनाया मृत्युः इत्युक्तं स एव। हिरण्यगर्भः मृत्यु इत्युक्ते सगुणब्रह्मैव। ब्रह्मपदं यद्यपि नोक्तं सगुणब्रह्मैव। तो सगुणब्रह्म अस्माकं सर्वेषाम् आत्मा भवति, आधारो भवति, आश्रयो भवति। अतएव तम् आश्रित्य ज्ञानं च कर्म च प्रवर्तेते। कर्म किं कर्म वक्षमाणम् अस्य ब्राह्मणस्य अन्तिममन्त्रे उच्यते। वक्षमाणं मन्त्रजपलक्षणं, मन्त्रजपरूपं कर्म विदित्स्यमानं तदेतानि जपेदिति अग्रे आगमिष्यति। ज्ञानं किम्? इदमेव ज्ञानम्। इदमित्युक्ते अस्मिन् ब्राह्मणे द्वयाः प्राजापत्याः इत्यारभ्य निरूप्यमाणम् एतत् सर्वम्। अत्र द्वयाः प्राजापत्या इति असुरप्रजापतेः द्विविधपुत्राः सन्ति। द्विविधपुत्राणाम् आख्यायिका उपासना अङ्गत्वेनैव अत्र प्रतिपादिता। अत्र प्रजापतेः पुत्रद्वयस्य वर्णनं यत्र अस्ति आख्यायिकायां, सा आख्यायिका प्राणोपासनार्थमेव अत्र आगता। अतएव यदुपासनम् अस्मिन् ब्राह्मणे प्रतिपाद्यते तदेव ज्ञानम्। अतएव ज्ञानं तु इदमेव निरूप्यमाणम्। अत्र आक्षेपं करोति ननु इदम् अभ्यारोह जपविधिविशेषो अर्थवादः। अत्र इदम् इत्युक्ते उपासनम्। अत्रोक्तम् उपासनं जपविधि। अभ्यारोह इत्युक्ते देवताप्राप्तिः अभ्यारोप उच्यते। उक्तं किम्? अभ्यारोहः इति देवताप्राप्तिः। आरोहणमित्युक्ते देवताभावप्राप्तिः अभ्यारोहः। अन्ते देवताम् अभिमुख्य आरोहणम् इति। देवताम् अभिमुख्य आरोहणं। देवताम् अभिमुख्य आरोहणम् इत्युक्ते देवताभावप्राप्तिः। गीताप्रेस् ग्रन्थे स्पष्टतया उक्तम्, अत्र नोक्तं। गीता आनन्दगिरिटीकायाम् उक्तम्, आनन्दगिरिटीकायामप्युक्तं। श्रीचरणैः तस्य प्रस्तावः एव न कृतः। अस्तु, अभ्यारोहः इत्युक्ते देवताभावप्राप्त्यर्थं यो मन्त्रजपः क्रियते, जपविधिः, तत् जपस्य विधिरस्ति। विधेः अर्थवादः। अत्र पश्य, इति मीमांसकानां नियमः। वेदे सर्वत्र आदौ विधिर्भवति,
विधेः अंगभूततया अर्थवादो भवति। अर्थवाद इति प्रशंसात्मकः किञ्चित् कर्म वा किमपि प्रशंसा वा क्रियते। यत्र विधिरस्ति विधेः अधिकारी भवति, कर्म भवति, कर्मणः अंगानि भवन्ति, एतत् सर्वम् अत्र कर्म भवति, कर्मणः फलं भवति, कर्मणः अंगानि अधिकारी च कर्ता च। अत्र अर्थवादः इत्युक्ते कदाचित् कर्तुः अर्थवादो भवति, कर्मणाम् अंगानाम् अर्थवादो भवति, अर्थवाद प्रशंसा। कदाचित् कर्मणः एव अर्थवादो भवति, कदाचित् कर्मफलस्य अर्थवादो भवति। एते अर्थवादाः सर्वेपि कर्मणा सम्बद्धाः, कर्मणः अंगभूताः एव। अतः एव तेषां स्वतन्त्रतया तात्पर्यं नास्ति। एवं मीमांसकानां नियमो अस्ति, तत् विस्मृतं मया वाक्यं। आम्नायस्य क्रियार्थत्वात् अतदर्थं न अनर्थक्यम् अतदर्थानाम्। आम्नायस्य क्रियार्थत्वात् आगतं किं पूर्वं? आम्नायस्य क्रियार्थत्वात्, आम्नानमिति वेदः, वेदस्य क्रियार्थत्वात्, क्रिया इत्युक्ते विध्यर्थं किमपि कर्म विदधाति। सो आम्नायस्य क्रियार्थत्वात् मीन्स् कस्यचित् विध्यर्थमेव, कस्यचन कर्मणः विधानार्थमेव वेदः अस्ति। समस्तस्य वेदस्य तात्पर्यं कर्मविधानमेव, कर्मविधिरेव इति मीमांसकानाम् अभिप्रायः। तत्र यो साक्षात् न विदधाति तत् अर्थवादः अनर्थक्यमुच्यते। अनर्थक्यमित्युच्यते तस्य व्यर्थत्वमिति। व्यर्थत्वम् इत्यस्य तात्पर्यं विधेः अंगभूततया सार्थक्यं भवति, स्वतन्त्रतया व्यर्थत्वं, स्वतन्त्रतया वैयर्थ्यं, स्वतन्त्रतया वैयर्थ्यं प्राप्नोति। किन्तु लैट् आन् माडु मेलिंद अदु रैट् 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 अदु सो स्वतन्त्रतया वैयर्थ्यं किन्तु विधेः अंगभूततया सार्थक्यम् एवम्। अत एव अर्थवादाः किं कुर्वन्ति? प्रशंसां कुर्वन्ति। प्रशंसायाः तात्पर्यं तस्य विधेः स्थावकत्वं, स्थावकम् इत्युक्ते स्तुतिपरं, विधेः स्तुतिपरं, विधेः अंगानां स्तुतिपरं। तेन किं भवति? अंगेषु किञ्चित् श्रद्धा भवति, आदरबुद्धिर्भवति, पूज्यबुद्धिर्भवति। तेन किं भवति? अंगानां वैशिष्ट्यं भवति। फलप्रशंसायां किं भवति? फलप्रशंसायाः फलं किं? तेन उत्साहेन तत्र प्रवर्तते। कर्मप्रशंसायां तत्रापि उत्साहेन कर्मणि प्रवर्तते। अधिकारिप्रशंसायाम् अधिकारी उत्साहेन कर्म आचरति। सर्वत्र अधिकारिणः उत्साहवर्धनाय अथवा श्रद्धावर्धनाय। सी अस्मत् संप्रदाये, अस्मत् शास्त्रे, हिन्दूधर्मे विविधकर्माणि सन्ति, किन्तु यद्यपि जनाः सन्ध्यावन्दनादिकं कर्माणि जानन्ति तथापि नाचरन्ति। किं कर्तव्यं? तेषां प्रोत्साहः कर्तव्यः। प्रोत्साहः कथं क्रियते? तत् कर्मणि कर्मविषये श्रद्धा उत्पादयितव्या, आदरबुद्धिः उत्पादयितव्या। तेन अन्यकर्माणि, लौकिककर्माणि किञ्चित् परित्यज्य एतत् कर्मण्येव रता भवन्ति, प्रवृत्ता भवन्ति। तदर्थं किञ्चित् आकर्षणं वा कार्यम्। आकर्षणमित्युक्ते आदरबुद्धिः उत्पादयितव्या। स एव अर्थवादः। अत एव पुराणकथाः श्रवणं, तत्र किमर्थं प्रवचनानि, किमर्थं? तत्र प्रशंसार्थं। कर्मणः प्रशंसा, कर्मफलस्य प्रशंसा, स्वर्गलोकस्य प्रशंसा, अधिकारिणः प्रशंसा। यो कर्म नाचरन्ति, कर्मफलं न प्राप्नुवन्ति, तस्य निन्दा च। तस्य का गतिर्भवति? दुर्गतिर्भवति। अस्य सद्गतिर्भवति। सद्गतेः प्रशंसा, दुर्गतेः निन्दा इत्यादिकं क्रियते। तेन किं भवति? तस्य आदरबुद्धिर्जायते, तेन तस्मिन् प्रवृत्तो भवति इति। अत एव अर्थवादस्य कियत् प्राधान्यमस्ति पश्य, प्रामुख्यं कियदस्ति। सर्वत्र उपदेशस्तु अर्थवादः एव। वेदे अस्ति, पुराणेषु अस्ति, प्रवचनेषु अस्ति, सर्वत्रापि कदाचित् लौकिककारणान्यपि उच्यन्ते, केवलं प्रशंसार्थं। तस्य आदरबुद्धिजननाय, आदरबुद्धिश्रद्धाबुद्धिजननाय, भक्तिजननाय। तेन जातादरः, जातश्रद्धः अयं साधकः तस्मिन् कर्मणि प्रवर्तते इति।
प्ररोचनाय प्रेरणाय एवं क्रियते। अस्तु, अतः अयं पूर्वपक्षी तदेव ब्रूते अभ्यारोप जप विधिः यो अस्ति, जप विधि विशेषः अस्ति, तस्य अयम् अर्थवादः, तस्य अर्थवादः एव। अर्थवादस्य न ज्ञाननिरूपणपरम्, अर्थवादस्य प्रयोजनं कर्म प्रशंसा, कर्म अङ्गानां प्रशंसा। तेन किं भवति? कर्मणि प्रवर्तनाय इत्युक्ते साधकः यथा कर्मणि प्रवृत्तो भवेत् तथा करणाय, कर्मणि तं प्रेरणाय। किन्तु अत्र उपासना उपदेशो नास्ति इति पूर्वपक्षिणः अभिप्रायः। न ज्ञाननिरूपणपरं, ज्ञानमत्र उपासनं नास्ति। अत्र या आख्यायिका अत्र अस्ति, प्राणोपासनस्य आख्यायिका अस्ति। प्राणस्य वैशिष्ट्यप्रतिपादनपर आख्यायिका इतः परमस्ति। तत् असुराः उद्गीते अतिक्रान्तुमिच्छन्ति, देवान् अतिक्रान्तुमिच्छन्ति, देवाः अपि अतिक्रान्तुमिच्छन्ति, असुराः आगत्य तं पापेन संयोजयन्ति इति आख्यायिका अग्रे आयाति। सो अत्र उपासनं नास्ति इति पूर्वपक्षी आक्षेपति। तत्र सिद्धान्ती ब्रूते न य एवं वेद इति वचनात्। अत्र य एवं वेद इति वचनमस्ति। तेन किं भवति? वेद इत्युक्ते ज्ञानम्, उपासनं च। वेद इति शब्दस्य अर्थः ज्ञानं वा उपासनं वा। तेन किं भवति? अस्य अयं तु मीमांसकः विधिपरः, अत एव विधिपरः शब्दप्रामाणिकः। अत एव यो श्रुतिं प्रमाणम् अङ्गीकृत्य तत्र यत्र सन्देहो जायते, अन्यत् श्रुतिवाक्यं दर्शयित्वा पश्य इदं वाक्यं दर्शयते, अवरिकी दर्शयन्ति, इदं वाक्यं पश्य, अनेन वाक्येन अस्य उपासनाविधिः सिद्ध्यति इति। उपासनाविधिः सिद्ध्यति अनेन वाक्येन इति तद्वाक्यं दर्शनीयं। कदाचित् साक्षात् वाक्यं नास्ति चेत् तस्य परोक्षवाक्यं वा लक्षरूपवाक्यं वा। कदाचित् विधिवाक्यं न भवति, किन्तु तत्र फलोक्तिर्भवति, फलवर्णनं भवति। एवं विविधकारणानि भवन्ति, तानि दर्शयितव्यानि मीमांसकाय। मीमांसक इत्युक्ते श्रुतिप्रामाणिकः इति। श्रुतिप्रामाणिकाय श्रुतिमेव नाङ्गीकरोति तस्य किमपि अन्यत् साधनं वक्तव्यं भवति। उपासनं तु शास्त्रविहितमेव, अत एव श्रुतिप्रमाणेनैव कर्म वा उपासनं वा श्रुतिप्रमाणेनैव सिद्ध्यति। अत एव श्रुतिप्रमाणमेव दर्शयितव्यं भवति। अत एव य एवं वेद इति वचनात्। द्वितीयटिप्पणं सत्यम् उपासनं विहितम्। अत्र पूर्वपक्षी ब्रूते न, द्वितीयटिप्पणं रांಗ್ ಪ್ಲೇಸ್ ನಲ್ಲಿ ಬಂದಿದೆ। ಆದ್ದರಿಂದ ಇಲ್ಲಿ ಉಪಾಸನೆಯನ್ನು ವಿಧಿಸಿದೆ ಅಂತ ಹೇಳಿ ಅದೇ ಕರೆಕ್ಟ್, ವಿಧಿಸಿದೆ ಇತಿ सम्यक्। अत्र उपासना करेक्टे, अत्र उपासना विहिता इति। य एवं वेद इति वाक्येन उपासना वाक्यं विधिवाक्यं दृश्यते। पुनः स एव मीमांसकः पुनरपि आक्षिपति। पश्य, उद्गीतप्रस्तावे पुराकल्पश्रवणात् उद्गीतविधिपरत्वम् इति चेत् उद्गीतप्रस्तावे, प्रस्ताव इत्युक्ते तस्य वर्णनसन्दर्भे प्रकरणे पुराकल्पश्रवणात्। पुराकल्प इत्युक्ते पुरागाथा, पुराकल्पीयं किमपि कथा, काचन गाथा, काचन पुरागाथा, पुराकल्पीयं कथावर्णनं दृश्यते, पूर्वमेवम् आसीदिति। तत्र प्राणसंवादः भवति। प्राण इत्युक्ते इन्द्रियाणां संवादः। इन्द्रियाः परस्परं किमुच्यते विचारं कुर्वन्ति, अस्मिन् देहे कः श्रेष्ठः इति संवादं कुर्वन्ति। अत एव प्राचीनकाले एवं संवादः अभूत् इति पुरागाथा उच्यते। उपासनं कुत्र अस्ति? पूर्वपक्षिणः आक्षेपः। पुरागाथा न तु उद्गीतविधिपरम्। अर्थवादः कर्मणः अङ्गभूतः, कर्म अङ्गानां प्रशंसकः। अयं ब्रूते पूर्वपक्षी उपासना विधिर्नास्ति, प्रशंसा अस्ति, अथवा प्राचीनकथा मात्रमस्ति, उपासना विधिर्नास्ति। अत एव इयं प्रशंसा
कर्मणः एव प्रशंसा न तु कर्मणः अन्यस्य उपासनस्य विधिः। कर्मणः अन्यस्य उपासना विधिर्नास्ति, कर्मणः एव प्रशंसा। इदं मीमांसा विषय एव। ग्रन्थमाश्रित्य अयं विचारः न सिद्धान्त न अन्ते सत्यम्। अत्र टिप्पणं पठामि। सत्यम् उपासनं विहितं न तु प्राणोपासनम् इति आक्षेपं करोति। उपासनं विहितं किन्तु प्राणोपासनं कुत्र कुत्र इति एतदर्थं न अप्रकरणात्। उद्गीतस्य च अन्यत्र विहितत्वं। उद्गीतकर्मैव अत्र विहितम् इति पूर्वपक्षिणो अभिप्रायः। सिद्धान्ती ब्रूते अत्र उद्गीतकर्म नोक्तम्। उद्गीतकर्मणः प्रकरणमेव नास्ति। नेदम् उद्गीतोपदेशस्य उद्गीतविधायकप्रकरणम्। उद्गीतकर्मणः विधायकप्रकरणं नास्ति। उद्गीतं तु उद्गीतरूपकर्म, उद्गानरूपकर्म सामवेदे दट् ओङ्कारसमेतम् उद्गीतम् अस्ति, तत् अन्यत्र कर्मकाण्डे अस्ति, नात्र। अतः अप्रकरणात् उद्गीतस्य च अन्यत्र विहितत्वात्। अन्यत्र छन्दोग्ये अन्यत्र विहितम् अत्र नास्ति। नेदम् उद्गीतविधायकप्रकरणं तत् कर्मकाण्डे विहितमेव। इदं तु उपासनाकाण्डं। उपनिषदमपि कर्मकाण्डं मन्यते पूर्वपक्षे। उपनिषदि कर्म प्राधान्यं नास्ति। प्रधानतया क्वचिदेव कर्माणि सन्ति। प्रधानतया ज्ञानं, ततो अनन्तरम् उपासनं, तत्रापि अहङ्ग्रहोपासनं ब्रह्मलोकप्राप्त्यर्थं। कदाचित् कानिचन अङ्गानि उच्यन्ते कर्माणि, किन्तु कर्माणि उपासनस्य अङ्गभूतान्येव, न तु स्वतन्त्रकर्माणि। स्वतन्त्रकर्माणि उपासनस्य अङ्गभूतानि इत्यनयोर्भेदः कः? स्वतन्त्रकर्मणां फलमुच्यते चेत् तत् फलप्राप्तये कर्माणि आचर्यन्ते। अत्र तु उपासनस्य अङ्गभूततया कर्माणि उच्यन्ते। तेन तानि कर्माणि स उपासकः एव करोति। उपासना समेतमेव समुच्चित्य, उपासनया समुच्चित्य आचरति ब्रह्मलोकप्राप्त्यर्थम्। अत एव उपनिषत्प्रसङ्गे उपनिषत्प्रकरणेषु यत्र क्वचित् कर्माणि सन्ति, तानि कर्माणि यत्र पठ्यन्ते, यस्मिन् उपासनाप्रकरणे पठ्यन्ते, तत् प्रकरणस्थ उपासनस्य अङ्गभूतानि। तत्तत् प्रकरणस्थस्य उपासनस्य अङ्गभूतानि भवन्ति। अस्य अर्थः उपासनस्य अङ्गभूतत्वेनैव यो उपासनस्य दीक्षां कृत्वा उपासनं करोति स एव अनुतिष्ठेत्, नान्यः। सः एवमनुष्ठाय, उपासनामनुष्ठाय कर्माङ्गसमेतम्, अङ्गभूतकर्मसमेतम् उपासनमनुष्ठाय ब्रह्मलोकं प्राप्नोति। ब्रह्मलोकमपि क्रममुक्त्यर्थम्। अत एव उपनिषदि प्राधान्येन साक्षात् मोक्षसाधनं ज्ञानं, क्रममोक्षसाधनं, क्रममुक्तिसाधनम् उपासनम्, उभयमेव विहितं। कर्माणि यद्यपि सन्ति तानि उपासनस्य अङ्गभूतान्येव अथवा अन्तःकरणशुद्ध्यर्थं वा आचरणीयानि। किन्तु कर्मफलप्रशंसापूर्वक केवलं कर्मफलार्थं कर्मणां विधानम् उपनिषत्सु न दृश्यते। प्रत्युत कर्मफलस्य निन्दैव दृश्यते बहुत्र। कर्मफलस्य निन्दा, स्वर्गादिलोकानां निन्दा, कर्मफलस्य निन्दा, दक्षिणायनमार्गस्य निन्दा, एतदेव दृश्यते। दक्षिणायनमार्गस्य प्रशंसा, कर्मणां प्रशंसा, कर्मफलस्य प्रशंसा, स्वर्गादीनां प्रशंसा केवल कर्मकाण्डे दृश्यते। वेदान्ते उपनिषत्सु नास्ति। अत्र पश्य। किन्तु मीमांसकः मन्यते सर्वत्रापि कर्मैव अस्ति, उपनिषत्सु अपि कर्मैव अस्ति। ज्ञानं नाम नास्त्येव। तर्हि उपनिषत्सु त्वं ब्रह्म सत्त्वमसि अहं ब्रह्मास्मि इत्यादि वाक्यानि सन्ति। तत् केवलं साधकस्य मुखस्तुत्यर्थमेव, प्रशंसार्थमेव। साधकः अहं ब्रह्मास्मि इति मत्वा उत्साहेन कर्म आचरति इति। पश्य, लौकिकजीवस्य प्रशंसार्थं तेन जीवः उच्छूनो भूत्वा, उच्छून इत्युक्ते उब्बिहोगि उब्बिहोगि उच्छूनो भूत्वा ओ कर्म उत्साहेन कर्म आचरति। पश्य, त्वं ब्रह्म इति बोधः जीवस्य मुखस्तुत्यर्थं, तेन तस्य उत्साहः वर्धनाय।
उत्साहवर्धनाय तत्त्वमसि वाक्यम् एवं कर्मकाण्डिनाम् अर्थः माध्वाः मन्यन्ते त्वम् ईश्वरात् भिन्नः इति त्वम् ईश्वरात् भिन्नत्वबोधनाय पूर्वकाले अपि द्वैतिनः आसन् शङ्कराचार्यस्य काले अपि द्वैतिनः आसन् लैक् पूर्वमीमांसकाः पूर्वमीमांसकाः वैशेषिकादयः किन्तु ते जीवस्य प्रशंसार्थमेव इति न मन्यन्ते जीवस्य ईश्वरप्राप्तिः सर्वत्र उक्ता किन्तु अत्र ईश्वर एव नास्ति मीमांसकानां पक्षे अत एव ते जीवस्य प्रशंसार्थमेव अत्र ब्रह्मत्वप्रतिपादनम् इति ते मन्यन्ते जीवस्य ईश्वर अधीनत्वप्रतिपादनमेव ईश्वरस्य अधीनत्वप्रतिपादनमेव माध्वानां पक्षः ईश्वरस्य अंगत्वेन प्रतिपादनं रामानुजां पक्षः जीवभावं परित्यज्य जीवभावस्य अविद्याकल्पितत्वात् अध्यास्तत्वात् अंदे जीवभाव इत्युक्ते जीवस्य चैतन्यरूपस्य जीवस्य चैतन्यस्वरूपस्य जीवस्य देहादिभिः सम्बन्धः अध्यारोपितः तत् अध्यारोपित सम्बन्धस्य ज्ञानेन अपनीय सस्वरूपे अवस्थानं मोक्षः सस्वरूपं तु ब्रह्मैव ब्रह्मात्मना अवगमः ब्रह्मात्मना अवस्थितिः एव मोक्षः इति अद्वैतिनां पक्षः पश्य मीमांसकास्तु मन्यन्ते कर्मठस्य कर्मिणः कर्तुः कर्मिणः प्रशंसा तेन कर्ता उत्साहितो भूत्वा कर्म आचरति तेन तत्फलं स्वर्गं प्राप्नोति महावाक्यस्य पश्य कतिविध व्याख्यानानि सन्ति एकस्यैव महावाक्यस्य कतिविध व्याख्यानानि अत एव कश्चन नूतनं व्याख्यानम् आनयति वयं तु सम्प्रदायव्याख्यानात् अभिनवं व्याख्यानमिति मत्वा सम्प्रदायव्याख्यानात् अभिनवं न साम्प्रदायव्याख्यानात् भिन्नं व्याख्यानमिति मत्वा तस्य किमुच्यते पीडां वा उत्पीडनं वा शोषणं वा न क्रियते भारतदेशे तत् युक्तियुक्तं चेत् अङ्गीकुर्महे तत् प्रसंग अननुगुणं चेत् प्रकरणस्य अननुगुणं चेत् तत् प्रकरणे न युज्यते इति खण्डनं कुर्मः निरासं कुर्मः किन्तु व्यक्तेः शोषणं वा उत्पीडनं वा हेरेटिक् इति कृत्वा पर्सिक्यूशन् इति कुर्वन्ति अन्यमतेषु तथा नास्ति यदि नूतनं व्याख्यानम् आनयति तद् न युज्यते इति युक्तितः खण्डयित्वा त्यजामः अन्येपि श्रोतारः पश्यन्ति युक्तितः अयं न युज्यते इति त्यजन्ति तावदेव तत्र कर्मठस्य कर्तुः प्रशंसा तु कर्मकाण्डे अस्त्येव अत्र किमर्थं कर्मकाण्डे कर्मप्रशंसा कर्तुप्रशंसा तत्र भवति कर्मफलस्य प्रशंसा तत् कर्मफलस्य निन्दां कृत्वा कर्मफलम् अनित्यमिति उक्त्वा नित्यसिद्धब्रह्मणः बोधनाय प्रवृत्तायाम् उपनिषदि पुनः कर्मप्रशंसा कर्मफलप्रशंसा किमर्थं क्रियते कर्मफलम् अनित्यम् इति मत्वा कर्मफलं परित्यज्य कर्मफलजनककर्माण्यपि परित्यज्य साधकः तेभ्यो विरक्तः सन् नित्यसिद्धब्रह्मस्वरूपं वेत्तुम् अत्र आगतः जिज्ञासया अत्र आगतः मुमुक्षुः तस्य पुनः कर्मप्रशंसा किमर्थं कर्मप्रशंसाम् अयं श्रोता श्रोतुम् आगतः कर्मप्रशंसां कर्तुः प्रशंसां श्रोतुमिच्छति तत् आत्मानं कर्तारं द्रष्टुं नेच्छति आत्मनः कर्तृत्वं विनाश्य ब्रह्मत्वं ज्ञातुमिच्छति अकर्तारं ज्ञातुमिच्छति अयं जिज्ञासु अयं मुमुक्षुः मुमुक्षवे आदौ कर्मफलनिन्दां कर्मनिन्दाम् अनित्यत्वं च प्रतिपाद्य पुनः कर्मप्रशंसा किमर्थं क्रियते अप्रासङ्गिकः अयं तु अप्रासङ्गिकः ईदृशप्रशंसा कर्मकाण्डे भवति अत्र किमर्थः अत एव अप्रकरणत्वात् नाङ्गीक्रियते यदि कश्चन एवं व्याख्यानं करोति न तत् दुर्व्याख्यानं न तु प्रसङ्गानुगुणं प्रकरणानुगुणम् इति तं परित्यजामः किन्तु तस्य व्यक्तेः तस्य व्याख्यानस्य निन्दा किन्तु व्यक्तेः पीडनं वा हिंसा वा इत्यादिकं न क्रियते अयं हिन्दूधर्मस्य विशेषः नूतनव्याख्यानम् आगच्छति किन्तु तस्य युक्तियुक्तं न वा इति युक्त्या विचार्य अनुभवानुगुणतया विचार्य तद् सदोषश्चेत् त्यज्यते निन्द्यते च
किन्तु पीडनं वा हिंसा वा न क्रियते हेरेटिक् इति वदन्ति हेरसि इत्युक्ते दट् अफीषियल् व्याख्यानमस्ति चर्च् परतः तस्य बैबल् ग्रन्थस्य व्याख्यानमस्ति ततः किञ्चित् अन्यद् व्याख्यानं करोति स हेरेटिक् उच्यते देन् स्टार्ट् पर्सिक्यूटिंग ಈಗ ಪರ್ಸಿಕ್ಯೂಷನ್ ಎಷ್ಟರ ಮಟ್ಟಿಗೆ ಹೋಗ್ತದೆ ಅಂದರೆ ಈಗ ಅಭಿನವ ಪದ್ಧತಯ ಆವಿಷ್ಕ್ರಿಯಂತೆ ತಸ್ಯ ಅಂತೆ ನೂತನ ವಿಧಾನೇನ ತಸ್ಯ उत्पीडनाय हिंसनाय क्रियन्ते अत एव तेषाम् इतिहासे यत् पीडनं दृश्यते रिलीजियस् पीडनं मतप्रेरित जनानां शोषणं हिंसा यद् दृश्यते तत् लौकिकद्वेषेण नोत्पन्नं लौकिक अभिमानेन वा अहङ्कारेण वा नोत्पन्नं लौकिक अभिमानम् इत्य वित्तार्थं स्त्रियर्थं राज्यार्थं युद्धानि भवन्ति जनाः परस्परं किन्तु तत्र युद्धं क्रियते चेत् तस्य तं पराजयति पराजितः राज्यं प्राप्य सुखी भवति किन्तु किमर्थम् उत्पीडनम् अकारणं किन्तु अत्र तेषां ग्रन्थप्रेरितमेव उत्पीडनं हिंसा च अत एव देवस्य नाम्ना कुर्वन्ति तेषां गाड् नाम्ना ग्रन्थनाम्ना कुर्वन्ति तादृशः भारतदेशे नास्ति तदवश्यं खण्डितम् एतत् विस्तरेण सूक्ष्मतया अवगन्तव्यं कुत इति चेत् अस्मत् हिन्दवः न जानन्ति सर्वमपि शास्त्रीयं मन्यन्ते अथवा तत् लौकिकं वा मन्यन्ते यदि मुस्लिं क्रिस्त जनाः एवं कुर्वन्ति जनान् पीडयन्ति चेत् एते मन्यन्ते एतादृशाः स्वार्थपराः एवं कुर्वन्ति एवं मतग्रन्थः एवम् उपदिशति किं मन्यन्ते मतग्रन्थः अन्यस्य पीडनं किमर्थम् उपदिशति सोऽपि ईश्वरभक्त एव हिन्दवाः अपि ईश्वरभक्ताः तस्य मन्दिरध्वंसः तस्य मन्दिरध्वंसनं हिन्दूनां पीडनं तेषां विनाशः किमर्थं कुर्वन्ति न कुर्वन्ति मतं तथा नोपदिशति अयं स्वार्थपरः सर्वमतेषु दुर्जनाः सन्ति सर्वमतसमाजेषु दुर्जनाः सन्ति तेषां मते अपि केचन दुर्जनाः सन्ति एवं सो उत्पीडनं हेज़् नो रिलीजन टेररिज्म हेज़् नो रिलीजन ऑल दिस इज नॉनसेंस इज क्रिएटेड दिस टेररिज्म हेज़् नो रिलीजन इज क्रिएटेड बाय दीस इडियट्स यारू दीस हिंदू इडियट्स मूर्खाः एते अयं हिंदू मूर्खैरेव कृतम् अविवेकिभिः तेषां ग्रन्थम् अपठित्वा तेषां सिद्धान्तम् अविज्ञाय उक्तम् इदं मूर्खतनम् अत एव एते एव तत् किमुच्यते परिहाराय विरोधिनः एते एव जाताः वस्तुतः तस्य मूलकारणं किम् एतादृशक्लेशस्य मूलकारणं कित् तत् मूलकारणस्य अन्वेषणे विफला जाताः मूलकारणं नावगच्छन्ति सी यूरोप् देशे समस्त इतिहासे पश्य यूरोप् देशे अथवा पश्चिमदेशेषु समस्त इतिहासे केवलं मतप्रेरितहिंसा इव दृश्यते मतात् अन्यरूपहिंसा अपि आसीत् किन्तु तस्य हिंसायाः स्वरूपं किञ्चित् अन्यद् भवति ते तं पराजित्य वित्तं गृहीत्वा गच्छन्ति किमर्थम् अकारणं पीडयन्ति हन्ति च घ्नन्ति च जनान् किमर्थं घ्नन्ति किन्तु अत एव ते ईश्वरप्रेरितः इति मनसि निस्सङ्कोचं निश्शङ्कया कुर्वन्ति ग्लानिं नानुभवन्ति ग्लानि गिल्ट् नानुभवन्ति अत एव निस्सङ्कोचं निश्शङ्कया निर्दयया क्रूरतया पीडयन्ति क्रूरत्वम् ईश्वरप्रेरितम् अस्मत् साधनम् इति क्रूरत्वम् ईश्वरप्रेरितम् ईश्वरप्राप्तेः साधनं भवति अत एव असुरत्वमेव ईश्वरसाधनम् इति तत्र उक्तं भवति अस्मत् शास्त्रे कुत्रचिदपि नास्ति असुरत्वम् ईश्वरसाधनमिति लौकिक अहङ्कारप्रेरितं द्वेषप्रेरितं भवेत् किन्तु तं निन्दित्वा तत्याजनाय प्रयतते शास्त्रं तादृश द्वेषस्य त्याजनाय हिंसायाः त्याजनाय शास्त्रम् उपदिशति किन्तु तेषां शास्त्रं हिंसामेव उपदिशति हिंसां प्रेरयति ते कथं प्रेरयति साधनत्वेन प्रेरयति तेन तस्य स्वर्गप्राप्तिर्भवति यो अन्यस्य हिंसां करोति स्वमते अप्रविष्टानां
स्वमतात् बहिर्भूतानां पीडनेन स्वर्गं प्राप्यते इति एवम् उपदिशति। अयं भेदः, अयं सूक्ष्मभेदः अस्मत् हिन्दुजनैरवगन्तव्यः। अधुनापि सन्ति एवं, अधुनापि एतस्मिन् कालेपि न सर्वाणि मतान्यपि आध्यात्मिकसाधनं सद्गुणानि सात्विकगुणान्येव उपदिशति, सात्विकगुणान् एव उपदिशन्ति। सर्वाण्यपि मतानि कथं परहिंसाम् उपदिशन्ति? परहिंसा कुत्रचिदपि कस्मिन्नपि मते नास्ति, कस्मिन्नपि मतग्रन्थे परहिंसा नास्ति, अकारणपरहिंसा नोपदिष्टा इति गान्धी महात्मा गान्ध्यादयः एवं वदन्ति। येषु अधुनापि जनेषु इयमेव बुद्धिः निरूढा वर्तते। किन्तु अयं तु महान् भ्रमः, अयं तु महान् भ्रमः, नेदं सत्यं। तेषां ग्रन्थे एव मतसाधनत्वेन, ईश्वरसाधनत्वेन, स्वर्गप्राप्तिसाधनत्वेनैव परपीडा उक्ता, उपदिष्टा, विहिता, परपीडा विहिता। अयं भेदः ಅವಗಂತವ್ಯ. ಎಷ್ಟೊತ್ತಪ್ಪ, ಎಷ್ಟೊತ್ತು ಟೈಮ್ ಇದೆ ಗಂತವ್ಯ? ಇದು ಕರೆಕ್ಟ್ ಇದೆ. ಯತ್ ವಾಕ್ಯಂ ಸಮಾಪಯಂ. ಅಪ್ರಕರಣಾತ್ ಉದ್ಗೀತಸ್ಯ ಚ ಅನ್ಯತ್ರ ವಿಹಿತತ್ವಾತ್. ಉದ್ಗೀತ ಕರ್ಮ ಅನ್ಯತ್ರ ಕುತ್ತ ಕರ್ಮಕಾಂಡೆ. ಉದ್ಗೀತ ರೂಪ ಕರ್ಮಕಾಂಡೆ ವಿಹಿತಮಸ್ತಿ. ನೇದಂ ಕರ್ಮ ಪ್ರಕರಣಂ ಕಿಂತು ಉಪಾಸನಾ ಪ್ರಕರಣಂ. ಜಪವಿಧಿರಸ್ತಿ, अभ्यारोह जपविधि, तत् जपविधिरपि उपासनस्य अंगभूतमेव. असतोमा सद्गमय इत्यादि त्रयाणां मंत्राणां जपविधिरस्ति, जपं कुर्यादिति विधिरस्ति, किन्तु तत् कर्म उपासनस्य अंगभूतमेव, न तु स्वतन्त्रतया उपासनं, स्वतन्त्रतया कर्म. अस्तु, विद्याप्रकरणत्वाच्च अस्याः. इदं तु विद्याप्रकरणम्. अप्रकरणम् इत्युक्ते कर्मप्रकरणं नास्ति, विद्याप्रकरणम्. अभ्यारोह जपस्य च अनित्यत्वात् एवंवित् प्रयोज्यत्वात्. अभ्यारोह जपस्य च अभ्यारोह जपं तु अनित्यम्. अनित्यम् इत्युक्ते तत् कर्म, तस्य फलम् अनित्यं, किन्तु उपासना अंगत्वेन चेत् न दोषः. एवंवित् प्रयोज्यत्वात् पंचमशि. एवंवित् प्राणविद्यायं जपकर्ता अंद्रे एवंवित् प्रयोज्यत्वात् इत्युक्ते एवंवित् इत्युक्ते उपासनावित्, उपासकः. उपासकेनैव आचरणीयत्वेन अयं जपः अत्र उपदिष्टः. अन्ते उपासनस्य अंगभूतत्वेनैव उपदिष्टः, न तु स्वतन्त्रकर्म. स्वतन्त्रकर्म चेत् तस्य फलम् अनित्यं भवति. अत्र फलमुच्यते, अत्र अस्य फलं नित्यफलं हिरण्यगर्भप्राप्तिः उच्यते. अत एव अनित्यफलरूपं कर्म स्वतन्त्रतया किमर्थम् उपदिशति? नोपदिशति, अप्रकरणम्. अस्तु, तद्धै लोकजिदेव इति च श्रुतेः. अन्ते तद्धैतत् लोकजिदेव. यो एतद् प्राणोपासनं कृत्वा अभ्यारोह जपविधिमपि तस्य अंगभूतं जपं करोति, तस्य फलं किम्? अत्र पश्य, वाक्यं य एवं वेद इति तदेकं वाक्यं. लोकफलं किं? फलदर्शनेन इदम् उपासनं वा कर्म वा ज्ञातुं शक्यते. फलमपि उपदिश्यते, लोकप्राप्ति, ब्रह्मलोकप्राप्ति. अनेन लिंगेन, लिंगमित्युक्ते सूचकम्, अनेन लिंगेन ज्ञायते एतत्तु उपासनमेव, न तु कर्म. ओके. विज्ञानस्य च नित्यत्वात्, विज्ञानस्य च नित्यवत् श्रवणात्, सारी, विज्ञानस्य च नित्यवत् श्रवणात् ई अभ्यारोह जपस्य च अनित्यत्वात्. वाक्यं त्रुटितं. तद्धैतत् लोकजिदेव इति च श्रुतेः. प्राणस्य वागादीनां शुद्ध्यशुद्धिवचनात् विविधकारणानि ब्रूते, न केवलम् एकं कारणम्, अन्यान्यपि कारणानि अत्र ब्रूते सिद्धान्ति. अन्यत् कारणं किं? शुद्ध्यशुद्धिवचनात्. प्राणस्य वागादीनां च, प्राणमुख्यप्राणः, वागादीनाम् अन्यप्राणः. सो प्राणस्य तत्र क्रमः अस्ति. पश्य, प्राणस्य प्राणस्य करेक्ट. प्राणः शुद्धः, वागादीनि अशुद्धानि. प्राणानां शुद्धत्वमुक्तं कथायाम् उच्यते. कथायाः तात्पर्यम्, अस्य आख्यायिकायाः तात्पर्यं प्राणस्य शुद्धिमत्वमुच्यते, इन्द्रियाणाम् अशुद्धत्वं. कुतः? स्वार्थेन ते गायन्ति.
स्वार्थेन इति गायन्ति असुराः आगत्य पाप्मना पापेन संयोजयन्ति अत एव इन्द्रियाणि स्वकीयव्यापारे अभिमानं कुर्वन्ति अत एव ते अशुद्धानि इन्द्रियाणि अशुद्धानि प्राणः कदाचित् पश्य अस्मत् श्वासः निरभिमानं करोति श्वासप्रश्वासः निरभिमानमेव भवति अत एव प्राणशुद्धः अभिमान अभावात् शुद्धः पापरहितः इति एवं प्राणस्य वागादीनां शुद्ध्यशुद्धिवचनं न हि अनुपास्यत्वे यदि प्राणस्य उपासनं न कर्तव्यं चेत् प्राणः शुद्धः इति किमर्थम् उपदिशति प्राणस्य शुद्धित्वे प्राणस्य उपासनं न चेत् केवलं तस्य शुद्धित्ववचनं किमर्थं न हि अनुपास्यत्वे प्राणस्य शुद्धिवचनं वागादीनां च सह उपन्यस्तानां तेन सह प्राणेन सह उपन्यस्तानाम् अशुद्धिवचनं वागादिनिन्दया मुख्यप्राणस्तुतिश्च अभिप्रेता उपपद्यते एतत् शुद्धिवचनं प्राणस्य शुद्धिवचनं वागादीनाम् अशुद्धिवचनं किमर्थम् इत्युक्ते वागादिनिन्दया अशुद्धित्वकथनेन वागादीनां निन्दा भवति प्राणस्य शुद्धित्ववचनेन तस्य स्तुतिर्भवति एवं मुख्यप्राणस्तुतिश्च अभिप्रेता उपपद्यते इंटेंडेड इति काणुसुत्तदे अल्लवे अभिप्रेता उपपद्यते अंदे दिस इज इंटेंडेड इति अत्र दृश्यते अस्तु मृत्युमतिक्रांतो दीप्यते फलमुच्यते मृत्युमतिक्रांतो दीप्यते इत्यादि फलवचनञ्च अस्य उपासनस्य फलं किं मृत्युमतिक्रान्तः मृत्युमपि अतिक्रामति इति मृत्युमतिक्रांतो दीप्यते इत्यादि फलवचनञ्च फलवचनमुच्यते अत्र पुनरपि आक्षेपः तर्हि मृत्युमतिक्रान्तः ब्रूते मृत्यु कः पूर्वपक्षी ब्रूते प्राणस्वरूप आपत्तेर्फलं तत् यद् वागादीनाम् अज्ञादिभावः यत्र मृत्युमतिक्रान्तः इत्युक्ते पुनरपि विरोधः अशनाया मृत्युः अन्त अत्र मृत्युरुच्यते अत्र मृत्युम् अतिक्रान्तो मृत्युम् अतिक्रम्य गच्छति न अत्र मृत्युः इन्द्रियेषु यद् अभिमानमस्ति भोगबुद्धिरस्ति इन्द्रियाणां यत् बहिर्मुखबुद्धिरस्ति इन्द्रियाणाम् अनिग्रहः अस्ति इन्द्रियाणाम् अनिग्रहः भोगविषयान् दृष्ट्वा यद् आकर्षणमस्ति भोगबुद्धिरस्ति स मृत्युः तम अतिक्रांतो भवति इत्युक्ते इंद्रिय विषयेभ्यः वैराग्यं प्राप्नोति तत्र स मृत्योरतिक्रमणम् इत्युक्ते इन्द्रियेषु अभिमानवशात् विषयैः आकृष्टो भवति अतएव विषय आकर्षणं परित्यजति इंद्रियाणां निग्रहो भवति इंद्रियेषु भोगबुद्धिं त्यजति तदा विरक्तो भवति अतएव मृत्युम् इत्युक्ते भोगबुद्धिं अतएव प्राणस्वरूप आपत्तेः फलं प्राणस्वरूप आपत्तिः इत्युक्ते भोगराहित्यं तदेव अत्र मृत्योरतिक्रमणं यद् वागादीनाम् अज्ञादिभावः तदा वागादय इन्द्रियाणि किं भवन्ति इन्द्रियाणि वाग्देवतां परित्यज्य जीवे तिष्ठन्ति इन्द्रियाणि देवतास्वरूपात् दूरं गत्वा जीवभावं प्राप्नुवन्ति तदा भोगपरायणानि भवन्ति यदा एकैकम् इन्द्रियं वैराग्यं संप्राप्य मीन्स विषयेभ्यः विरक्तः सन् देवभावं प्राप्नोति यदा प्राणोपासनेन किं करोति अभिमानं परित्यजति तदा किं भवति एकैकम् इन्द्रियं देवभावं प्राप्नोति शुद्धं भवति तानि देवानि हिरण्यगर्भस्य अङ्गानि भवन्ति तदेव प्रजापतिशुद्धः प्राणः शुद्धः इंद्रियाण्यपि देवभावं प्राप्ति इंद्रियैरपि देवभावे प्राप्ते सति ते अपि शुद्धानि भवन्ति एवमिति अस्तु अयं विषयः समाप्तः अनन्तरं शुद्धि चर्चा अभि नूतन चर्चा विशुद्ध्यादिगुणाः प्राणे तथ्यतः एव सन्ति अनन्तरं पूर्वपक्षी आक्षिपति प्राणोपासनमस्ति किन्तु विशुद्धिगुणं अन्येपि गुणाः प्राणे न सन्ति अत एव नेदं प्राणस्य उपासनमिति नाङ्गीकरोति इतत् प्राणस्य उपासनमेव प्राणस्य अत्र ये गुणाः वर्णिताः ते गुणाः अत्र सन्ति इति प्रतिपाद्यते अनन्तर चर्चायाम् अस्तु ओम शान्तिः हरिः ओम श्री गुरुभ्यो नमः हरिः ओम तत्सत्।